अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनित्रयम्। श्रौत्रार्हन्ति जनिर्गुणैर्महर्षिभिर्हरदिवन्तोऽष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिपात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतुभ्यः नमऋषिभ्यः मुनिभ्यः गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद् पठितं तत् एकवारं स्मरामः। वयं तावत् वैयाकरण सिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृतं तत्प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 88तमः पाठः गतपाठः प्रवृत्तः। नैव 88तमः। अष्टसप्ततितमः। 88तमः खलु? हा, आम् आम् 88तमः नवसप्ततिः। तस्मिन् 88तमे पाठे सर्वादौ वयं सूत्रं यत् पठितवन्तः तत् आसीत् रदाभ्यां निष्ठातो नः पूर्वस्य जलः इति। अस्य सूत्रस्य अर्थः दृष्टः यत् रेफ दकाराभ्यां परस्य निष्ठा तकारस्य नः स्यात् नाम नकारादेशः भवति इति। निष्ठापेक्षया पूर्वस्य धातोर्दकारस्य च नकारादेशः भवति इति। श्रृ धातोः क्तप्रत्यये ऋत इद्धातोः इत्यनेन इत्त्वम् अरपरत्वं च विधाय दीर्घादिकं कृत्वा णत्वं च कृत्वा तकारस्य नकारः तदनन्तरं णत्वं कृत्वा शीर्णः इति रूपं साधितम्। कार्तिः इत्यत्र तु निष्ठातकारस्य नकारः न भवति। कुतः? यतः असिद्धं बहिरङ्गमन्तरङ्गे इति उक्तत्वात् बहिरङ्गत्वेन वृद्धेः असिद्धत्वात् प्रकृते न भवति। कुत्र न भवति? कृतस्य अपत्यं कार्तिः, अतः अत्र णत्वं न भवति इति अस्माभिः तत्र पठितं विचारितम्। तदनन्तरं तत्र सूत्रम् अस्माभिः पठितं संयोगादेरातो धातोर्यण्वतः इति। यः धातुः संयोगादिः अस्ति, आकारान्तः अस्ति, अपि च यणवान् अस्ति, तादृशात् परतः विद्यमानस्य निष्ठातकारस्य नकारः भवति इति सूत्रस्य अर्थः दृष्टः। द्राणः, स्त्यायनः, ग्लानः इति इमानि रूपाणि तत्र क्रमशः अस्माभिः साधितानि मान्याः इति गते पाठे पठितम्। इदानीं तावत् अस्माकं क्रमे नवसप्ततितमः पाठः खलु? आम्, नवसप्ततितमः पाठः आरब्धः भवति। आम्, तत्र अग्रिमं सूत्रम् अधुना पठामः। तत् सूत्रं भवति एवं ल्वादिभ्यः इति। तत्र लू आदिः येषां ते ल्वादयः एवं विग्रहः क्रियते। नाम एते केचन धातवः एव। तर्हि प्रकृते तदेव रदाभ्यां निष्ठातो नः पूर्वस्य चतः इत्यतः निष्ठातः नः इति च अनुवर्तते। सूत्रार्थः उच्यते यत् एकविंशतेर्लूयादिभ्यः प्राग्वत्। एते लू नाम तत्र श्नाविकरणः खलु लू धातुः। लुनाति, लुनीतः, लुनन्ति इत्यादीनि रूपाणि भवन्ति। तत्र लू इत्यतः आरभ्य तत्र अग्रे ये एकविंशतिः धातवः भवन्ति तेषाम् एकविंशतेः धातूनां यः गणः सः गणः ल्वादिगणः इत्युच्यते।
तर्हि एभ्यः प्राग्वत् भवति नाम निष्ठातकारस्य नकारादेशः पूर्वदेव भवति। लूनः इति। तर्हि लू धातोः क्तप्रत्ययः तस्य त अवशिष्यते। ल्वादिभ्यः इत्यनेन सूत्रेण नकारादेशः भवति लून लूनः। लूञ्छेदने इति धातुः अत्र भवति इति वयं जानीमः। तत्र ज्या वयोहानो इत्यपि कश्चन धातुः भवति। ज्या वयोहानो इति धातोः निष्ठासूत्रेण क्तप्रत्ययः भवति ज्यात इति स्थिते। ततः कथयति ग्रहीज्या नाम ग्रहीज्या वै व्यधिवष्टि विचति गृच्छति गृच्छति वज्जीनाम् इति च इत्यनेन सूत्रेण ज्या इति धातौ यः यकारः तस्य सम्प्रसारणं भवति इकारः। ज इ आ सम्प्रसारणाच्च इत्यनेन पूर्वरूपं जि अ, ततः नाम इकार आकारयोः पूर्वरूपं भवति जि ता इति जायते। हलः इत्यनेन दीर्घः भवति जीता। ल्वादिभ्यः इत्यनेन तकारस्य नकारः भवति जीन विभक्तिकार्यं कृत्वा जीनः इति प्रयोगः सिद्धः भवति। नाम तदेव यस्य वयसः हानिः जाता वर्तते, वृद्धावस्था येन प्राप्ता वर्तते, तादृशः वृद्धः जीनः भवति इति अस्य अर्थः अवगन्तव्यः मन्ये। इति अस्ति विषयः। एतावान् विषयः स्पष्टः स्यात् इति चिन्तयामि। आम् आम् आम्। ततः अत्र सूत्रं वर्तते वार्तिकमस्ति दुग्वोर्दीर्घश्च इति। दुश्च गुश्च दुगु तयोः दुग्वोः इति अत्र षष्ठ्यन्तं पदं भवति। दीर्घः प्रथमान्तं च इति अव्ययम्। वार्तिकस्य अर्थः भवति यत् दु अपि च गु इति एतौ द्वौ यौ धातु स्तः। दु धातुः गत्यर्थकः अस्ति, दु धातुः उपतापार्थः अस्ति। तद् अत्र कथयन्नेव अस्ति दुगतौ दूनः। तर्हि दु धातोः क्तप्रत्ययः भवति। वार्तिकेन कार्यद्वयं भवति। क्तप्रत्ययस्य नकारादेशः किञ्च धातौ विद्यमानस्य उकारस्य दीर्घादेशोऽपि भवति। दूनः इति प्रयोगः जायते। दीर्घः केन सूत्रः? अनेन वार्तिकेनैव दु ओ दीर्घश्च। दीर्घस्य अस्तु अस्तु। दु तु टु टुदु उपतापे टु इत्यस्य इति संज्ञा भवति आदिनीटुडवः दु इति अवशिष्यते। उपतापार्थः उपतापार्थकः एषः धातुः अस्ति। ततः नैव एषः कथ्यते इत्ययं तु न गृह्यते। आम् आम्। एषः धातुः तु अत्र न गृह्यते। तर्हि प्रकृते दु इति अन्यः कश्चन धातुः अस्ति गत्यर्थकः, सः एव गृह्यते। उपतापार्थकः यः ट्वित् धातुः अस्ति टु इत यस्य सः ट्वित् सः न अत्र गृह्यते। कुतः न गृह्यते? सानुबन्धकत्वात् इति। नाम तत्र वार्तिके निरनुबन्धकः पठितः दू धातुः। अतः दू इति गत्यर्थकः एव अत्र गृह्यते। दू उपतापार्थकः यः अस्ति सः न गृह्यते। कुतः? एका परिभाषा निरनुबन्धकस्य ग्रहणेन सानुबन्धकस्य ग्रहणम् इति। नाम सूत्रे वार्तिके दु इति अनुबन्धरहितः धातुः पठितः अस्ति। अतः अनुबन्धरहितस्य यदि ग्रहणं कृतं तर्हि सानुबन्धक तादृशः एव सानुबन्धकः यः अन्यः धातुः तस्य ग्रहणं न क्रियते इत्युच्यते। अतः प्रकृते टु अ, टु किम् अस्ति महोदय? सः तु भिन्नः, तस्य विचारः पृथक्तया करिष्यते। टु अन्यः धातुः अस्ति वा? आम् आम्। दुग्गुवोः नै नै टु टु क्षन्तव्य एकक्षणं। टु धातुः नास्ति। टु तु अत्र अनुबन्धः अस्ति। टु तु उपतापे टु इति अनुबन्धः अस्ति। ओ दु इति धातुः अस्ति। दुटु इति अस्ति वा तर्हि धातु? धातुः दु अस्ति, हा परन्तु टु किम् अस्ति वा? अनुबन्धः अस्ति।
तस्य अनुबन्धः धातोः वा? धातोः अनुबन्धः अस्ति। तर्हि सानुबन्धः धातु दु टु भवति वा टु डु भवति वा? टुदु, टुदुपत। टुडु भवति ओ एवम् अस्तु। धातुद्वयमस्ति, एकः अस्ति दुगतौ, सः ट्वित् नास्ति। टुदूपतापे एषः ट्वित् अस्ति। अवगतम्। ट्वित्तवार्तिके ट्वित् न स्वीक्रियते, निरनुबन्धकः दु एव स्वीक्रियते। अव अतः अवगतम्। आ, अतः सः अत्र न गृह्यते सानुबन्धकत्वात्, नाम निरनुबन्धकग्रहणेन सानुबन्धकस्य ग्रहणम् इत्युक्तत्वात् इति अत्र विचारः अस्ति। तर्हि अर्थभेदः भवति। गत्यर्थकः एव दु इति स्वीक्रियते, उपतापार्थकः दु अत्र न स्वीक्रियते, यः टित् अस्ति इति भावः। सम्यक् अवगम्यते वा? आम् आम् अवगतम्। अत्र काव्यप्रयोगमपि दर्शयति। मृदुतया दुतया इति माघः इति। तर्हि तत्र अ, माघेन दु इति धातोः क्तान्तः प्रयोगः दुतया इति तृतीयान्तः प्रयोगः कृतः अस्ति। दु धातोः क्तप्रत्ययं कृत्वा तत्र टापञ्च कृत्वा दुता, यथा गता, पठिता इत्यादयः क्तान्तप्रयोगाः भवन्ति। तद्वत् माघेन क्तान्तः एषः प्रयोगः कृतः अस्ति। अतः माघप्रयोगं दृष्ट्वा ज्ञायते यत् प्रकृते अ, तत्र यः धातुः अस्ति सः गत्यर्थकः एव स्वीक्रियते इति। दुगोर्दीर्घश्च। हम्म। अत्र प्रसङ्गे माघप्रसङ्गे अत्र उपतापार्थः अस्ति। अतः उपतापार्थे तु नत्वं दीर्घः च न भवति। यदि उपतापार्थे अपि नत्वं दीर्घः यदि भवेत् तर्हि मृदुतया दूनया इति प्रयोगं कुर्यात् कः माघः, परन्तु सः तथा न कृतवान् इति भावः। अत्र पश्यन्तु, इति माघकाव्ये दुतशब्दं साधयितुमाह टुदूपतापे इति। नाम सः तु प्रयोगः टुदूपतापे इति धातुद्वारा सिद्ध्यति इति अत्र विश्लेषणम् अस्ति मान्यः। तत्र तु आ, दु गतौ इति नास्ति किल तत्र तु टु दु टुदु उपता। उपतापार्थकः अस्ति। हा तर्हि तत्र तु निष्ठाप्रत्ययेन नकारः न भवति किल? न भवति, न भवति अस्तु अस्तु ओके। इत्येव। उदाहरणमेव अस्ति न पूर्वस्य उदाहरणमस्ति किल? आमाम्, उदाहरणं सम्यक्। आम्। द्वितीयः धातुः अस्ति वार्तिके गु, गूणः इति। तर्हि गु धातुः पुरीषोत्सर्गे भवति। पुरीषं नाम मलं, तस्य उत्सर्गं तस्य निष्कासनार्थे भवति। तर्हि गु धातोः क्तप्रत्ययः तस्य त अवशिष्यते, दुगोर्दीर्घश्च इत्यनेन धातोः दीर्घः तकारस्य च नकारः गूणः। हम्म, इति अत्र विषयः अस्ति। स्पष्टम्? सम्यक् सम्यक्। वार्तिकम् अन्यदपि अत्र अस्ति एकं पूयो विनाशे इति। नाम पूयपवने इति धातोः क्तप्रत्ययः अपि च निष्ठातकारस्य नकारादेशः यः भवति, निष्ठातकारस्य नकारादेशः भवति परन्तु विनाशार्थे।
इति। तर्हि पश्यन्तु पूनाः यवाः, पूधातोः क्तप्रत्ययः, तस्य नकारादेशः, परन्तु विनाशार्थे, कोऽर्थः विनष्टाः इत्यर्थः। नाम एते यवाः अधुना सम्यक् न सन्ति, नष्टाः वर्तन्ते इति भावः। अतः तकारस्य नकारादेशः अपि अर्थं परिवर्तयति। पश्यन्तु, पूताः यवाः चेत् नाम पवित्रीकृताः अथवा पवित्राः यवाः इति तत्र अर्थः। पूनाः यवाः नाम विनष्टाः, तत्र कीटोत्पत्तिः जाता अथवा दुर्गन्धादिकम् उत्पन्नं पुरातनत्वात् अतः नष्टम् इति तत्र अर्थः गन्तव्यः मन्ये। सम्यक्। तदेव अग्रे कथयति, आम्, पूतम् अन्यत्, नाम पूतं नाम पवित्रं, तस्य अर्थभेदः भवति। तर्हि एकस्य वर्णस्य परिवर्तनेन एवम् अर्थपरिवर्तनं जायते इति भावः। विनाशविवक्षा नास्ति, अतः तत्र तकारस्य नकारोऽपि न भवति, पूतम् इत्येव भवति इति। पूर् धातुः तु पवित्रार्थे अस्ति किल? भूमि पवने पवित्रं कर्तुम् इति अर्थे। पवनार्थ पूय् पवने इति अस्ति वा धातु? आम् आम् आम्। पुय् विनाशे अपि ओ एतत्तु वार्तिकमस्ति, अस्तु वार्तिकम् अस्तु, एवम्, अस्तु अस्तु, समीचीनं। तथा अस्ति। ततः अग्रे कथयति, सिनोतेर्ग्रासकर्मकर्तृकस्य इति। कोऽर्थः? सिनोतेः सि इति धातुः वर्तते, ष्ञबन्धने तस्य ञकारस्य इति संज्ञा भवति, धात्वादेशः सः इत्यनेन षकारस्य सकारः भवति, सि इति अवशिष्यते। तर्हि तस्मात् धातोः ष्टिपानिर्देशः कृतः अस्ति अत्र, सिनोतेः नाम सि इति धातोः अ, तत्र अ, ग्रासः यदा कर्मकर्ता भवति, ग्रासः कर्मकर्ता यस्य धातोः सी धातोः तादृशात् ग्रासकर्तृ ग्रासकर्मकर्तृकस्य सी धातोः अथवा तादृशात् ग्रासकर्मकर्तृकात् सी धातोः परतः विहितः यः निष्ठातकारः सः नकारः भवति इति। कर्मकर्ता नाम कोऽर्थः? कर्म एव कर्ता, कर्म एव कर्तृत्वेन यत्र विवक्ष्यते सः कर्मकर्ता भवति। कर्मवत् कर्मणा तुल्यक्रियः इत्यादिषु चर्चा सा क्रियते कौमुद्याम्। तर्हि प्रकृते सिनोग्रासः इति उदाह्रियते। सी धातोः क्तप्रत्ययः, तस्य त अवशिष्यते, तकारस्य नकारादेशः सिनोतेर्ग्रासकर्मकर्तृकस्य इत्यनेन क्रियते। तर्हि सिनोग्रासः नाम कोऽर्थः? न तादृशः ग्रासः यः बद्धः वर्तते, स्वयमेव बद्धः वर्तते, सः सिनः भवति। व्याख्याता किं कथयति पश्यामि भाष्ये। कर्मैव कर्ता कर्मकर्ता, ग्रासः कर्मकर्ता यस्य सः ग्रासकर्मकर्तृकः, तस्मात् श्रियम्। हा, नाम अर्थदृष्ट्या बहु तत्र विवरणम् एषः न दत्तवान् कार्तिकः। तर्हि ग्रासः इति तु ज्ञायते, ग्रासशब्दस्य अर्थः कः? न, तदेव तत्र यत् वयं किमपि अन्नं वा रोटिकां वा यत् खादामः, तस्य हस्ते मुखे प्रेषणात् पूर्वं हस्ते स्वीकरणं कुर्मः खलु, हस्ते वाचमसे वा स्वीकृत्य मुखे प्रेषयामः, तर्हि हस्ते
यावदन्नम् आयाति यद् मुखे वयं पूरयामः तदन्नं ग्रासः इत्युच्यते। एवं वा? अहं अहं चिन्तितवती ग्रास् इति अस्ति आङ्ग्लभाषायाम्। न न न, तत्तु सः तु संस्कृते घासः इति भवति। ओ अस्तु, सः घासः अस्ति। घासः, उसको हिंदी में भी घास बोलते हैं, बट हा हा। सः संस्कृतशब्दः एव घासः। एषः अस्ति ग्रासः, जिसको हिंदी में बोलते हैं नेवाला। दीवा अ, क्या बोलते हैं? निवाला निवाला, कन्नड़ में बोलते हैं तुत्तु। आ- ओ। आंध्रलो कूड़ा भवेत् भवेत्। न आप जानामि किम् अस्ति। हाँ, एक बार आप चैट जीटीपी अथवा कहीं देखिए कि ग्रास को हिंदी में क्या बोलते हैं। अस्तु अस्तु, पश्यामि। जैसे श्राद्धादियों में आपने सुना होगा गोग्रास। आम् आम्। तो गोग्रास का क्या तात्पर्य है? मतलब कि गाय को खाने के लिए दिया जाने वाला कुछ भाग, कोई रोटी, मीठी रोटी, चावल अथवा कुछ भी। तो हम भी जो वयमपि यत् खादामः खलु, चिन्तयतु रोटिकां भोक्तुमारब्धवन्तः, तर्हि रोटिकायाः एकं खण्डं त्रोटयित्वा स्वीकुर्मः, तत्र शाकं संश्लेष्य मुखे पूरयामः। तर्हि तत् मुखे पूर्यते यदन्नं हस्ते स्वीकृत्य सः ग्रासः इत्युच्यते। अत्र मम पहाडी भाषायां हिमाचले तस्य कृते केवलं ग्रा इति वदन्ति, स लुप्तः अत्र। बहवः शब्दाः अत्रापि संस्कृते सन्ति, सर्वत्र भवन्ति एव, ग्रा तावदेव वदन्ति। आङ्ग्ले तदर्थं कः व्यवहारः न ज्ञायते, प्रायः न स्यात्। कन्नडे अस्ति तर्हि तेलुगु मध्येपि अवश्यं स्यात् इति मम विश्वासः अस्ति, यतः कन्नड तेलुगु भाषाद्वयमपि समानं समीपे अस्ति। कन्नडे तुत्तु इति वदन्ति, हिन्द्यां नेवाला, ग्रा इति यत्र पहाडी भाषायां ग्रासः इति। मार्सल् इति वदन्ति यत् भोजनस्य किम्, आ, ईषत् यत् भोजनं खादामः तत् ग्रास इति। अस्तु। हम्म। अस्तु महोदय। हा, तर्हि एकवारं जानन्तु तेलुगु मध्ये किं कदाचित् ज्ञायेत पश्चादपि पश्यन्तु। तर्हि अत्र सिनोग्रासः नाम कोऽर्थः, एषः ग्रासः बद्धः अस्ति। वयं ग्रासं बद्ध्वा मुखे नयामः, नाम यद् भोजनं भवति खलु, तत् स्वयमेव मुखे न गच्छति खलु। अन्नं वा रोटिका वा यत्किमपि वा, यः कोऽपि वा भक्षणीयः पदार्थः अस्ति, तस्य वयं हस्ते बन्धनं कुर्मः, बद्ध्वा मुखे स्थापयामः। बन्धनं नाम किमपि रज्ज्वा बन्धनं न, हस्ताङ्गुलिषु अथवा हस्ते एव बद्ध्वा तत् मुखं प्रति नयामः, येन तत् अन्तः प्रविशेत्। कर्मकर्ता किं भवति नाम, अत्र सौकर्यातिशयिता भवति। नाम खाद्यं यत् द्रव्यं वर्तते, खाद्यः यः पदार्थः वर्तते, सः तथा फ्लेक्सिबल् अथवा तथा सरलः वर्तते, यत् मया तु ग्रासकरणस्य अपेक्षा एव न करणीया, किञ्चिदेव नाम तत् पूर्वमेव तस्य ग्रासरूपम् अस्ति, स्वयमेव ग्रासरूपं तस्य जातं वर्तते। अथवा किमपि बहु हार्ड रोटी का अस्ति, हार्ड पूरी का अस्ति, डोसा बहुत ठीक नहीं बना है, उसे तोड़ करके अच्छे से जो है उसको अच्छे से उसका ग्रास बना के मुंह में ले जाना है इति नास्ति, परंतु तत् सरलतया एव गच्छन् अस्ति मुखे, यथा स्वयमेव गच्छन् स्यात्। यदा अतीव बुभुक्षा भवति तदा तथा भवति। अतः यत्र कस्याश्चित् क्रियायाः सौकर्यातिशयित्वं गम्यमानं भवति, तत्र कर्म कर्तृत्वेन विवक्ष्यते इति। अतः ग्रासः अत्र कर्मकर्ता वर्तते। अस्मिन् विषये चर्चा अचिरेण तत्र भूषणसारग्रन्थे अपि भविष्यति, अतः एव तत्र एकं सूत्रं दृष्ट्वा आगच्छन्तु इति उक्तवान्। कर्मवत् कर्मणा तुल्यक्रिया, तस्य
तत्सूत्रं नावगम्यते चेत् परन्तु तस्य या पूर्वपीठिका अवतरणिका कौमुद्याम् उक्ता वर्तते सा द्रष्टव्या, ततः कर्मकर्ता अवगम्यते। अस्तु, कर्मकर्ता कर्तुः चर्चा यद्यपि कौमुद्याम् अन्यत्र कृता अस्ति, अत्र यदि पूर्णतया कर्मकर्तुः स्पष्टता नास्ति तर्हि अपि एतेन वार्तिकेन तु सीधातोः विहितस्य क्तप्रत्ययस्य नकारादेशः विहितः तावदेव। तत्र सूत्रं किमस्ति महोदय कर्मकर्ता इत्यस्य? कर्मवत् कर्मणा तुल्यक्रिया। कर्मवत् कर्मणा। अस्य सूत्रस्य उत्पीठिका अवगन्तव्या सम्यक्तया। अष्टाध्यायी.com मध्ये मया सा उत्पीठिका न लक्षिता। हार्ड् पुस्तकात् अवगच्छन्तु, तत्र अस्ति विषयः। तस्य अवतरणिकायां सन्ति केचन विषयाः। सम्यक्। न तत्र बुक् मध्ये पुस्तके मध्ये अस्ति वा महोदय तत्र? हा, अत्र अवतरणिका न लक्षिता मे अष्टाध्यायी.com मध्ये। ओ एवं वा, अथवा अस्तु। कौमुदी पुस्तके स्यात्। कौमुदी पुस्तके नाम पश्यामि, अत्रापि अस्तु। साफ्ट् पुस्तकम् अस्ति, वैयाकरणसिद्धान्तकौमुदी हम्म। अष्टाध्यायी.com मध्ये। तत्र कर्मकर्तृप्रकरणम् अस्ति, अत्र पश्यन्तु। अत्र ते गम्यते चेत् अत्र कर्म कर्तृत्वं प्रकरणम् अत्र अस्ति, एषा उत्पीठिका अवगन्तव्या, अस्तु महोदय, पठामि। तदा ज्ञायते। अस्तु। प्रत्युदाहरणमस्ति अत्र। ग्रासः इति किं नाम ग्रासार्थे गम्यमाने एव एषः नकारः भवति। ग्रासार्थः यदि नास्ति तदा न भवति। सितापाशेन सूकरी इति। पाशेन सूकरी सिता नाम बद्धा। अत्र सि धातोक्तप्रत्ययस्य नकारादेशः न भवति। यत् तत्र ग्रासार्थः नास्ति, अत्र तु सूकर्यर्थः अस्ति। सूकरी नाम सूकरस्य पत्नी अथवा स्त्रीसूकरी। पिगन् किमपि वदन्ति खलु सुवर्को। पिग् इंग्लिश इति वदन्ति, पिग् किं इति। पिग् पिग् हाँ पिगन् तो पिग् भिन्नम् इति वदन्ति। पिग् पिग् हाँ सॉरी। अतः अत्र तकारस्य नकारादेशः न भवति, यत् ग्रासार्थः नास्ति। कर्मकर्तृकस्य इति किं नाम कर्मकर्ता एव स्यात् सः ग्रासः। सितः ग्रासः देवदत्तेन। अत्र तु ग्रासः कर्म एव अस्ति, कर्मकर्ता नास्ति। कर्म एव अस्ति इति कारणात् अपि तकारस्य नकारः नास्ति। अतः एतावान् अर्थः अत्र अपेक्षितः, तदा एव तकारस्य नकारो भवति इति भावः। स्पष्टं वा मान्यः? आम् आं महोदय, स्पष्टमस्ति। सम्यक्। तर्हि अद्य अहं चिन्तयामि एतावत् पर्याप्तम्। समीचीनं, पर्याप्तमस्ति। ओदितश्च इत्यतः अग्रे पठिष्यामि। अग्रे। मङ्गलम्। ॐ पौत्रार्हन्ति चणैर्वण्णैर्महर्षिभिर्दिवम् तोष्टुयमानोऽप्यगुणो विभ्रविजयते करा। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यमान्याः एवञ्च वैयाकरणसिद्धान्तकौमुदीग्रन्थस्य पूर्वकृतन्तप्रकरणस्यास्य एषः अस्माकं क्रमे नवसप्ततितमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्याः नमो नमः। शुभदिनम्।